वर्णक्रमः सर्वमूलभूतोऽपि अच्छा वाक्चतुष्टयस्य परा पश्यन्ति मध्यमा वैगरी रूपस्य मूलाधिष्ठानं संविद्रूपा परा वागेव सह तया चतुर्षणां सम्मीलने पंचधा प्रसरः स एव वर्णक्रमः। श्री श्रोत्रादि पंचक प्रसरेण संवित् प्रसरः तस्य ब्रह्म विष्णु रुद्र सदाशिव ईश्वर रूप कारण पंचकस्य प्रसरेण संवित् क्रमः शब्दस्पर्श रूप रसगंध रूपेण प्रसृतो रथ क्रम इत्येवं निखिलोऽयं संवित्थाम क्रम एव। वर्णादेव सृष्टि इति नय्येन पूर्वोक्तः सर्वप्रकारः सर्वसृष्टिक्रमे अंतर्भूतः अनन्तरं स्थितिक्रमे खगेन्द्रनाथ कूर्मनाथ शेषनाथ मच्छन्दनाथ ज्ञान सिद्धाः चत्वारो जागृत स्वप्न सुषुप्ति तुरीयातीत क्रमेण स्पर्शादि विषय चतुष्टयं व्याप्य पूर्ण स्वातंत्र्य विभवा लोकयात्रां प्रवर्तयन्ति निर्वहन्ति पारयन्ति च। एभिरेव चतुर्भिर्ज्ञान सिद्धैः स्थितिक्रमः पार्यते। अतः परम सा एव शक्तिः परा परापरा अपरा भेदेन त्रिविधा। तत्र त्रिशूलादि येन अत्र अस्माकं कक्षायां तन्त्रसारः अधीतं ते जानन्ति। तत् त्रिशूलस्य परा अपरा परापरा इति पराभेदेन त्रिविधा ज्ञानक्रिया भेदेन षोडा व्यावहारिकी सा शक्तिः दृश्यते। यकारादि हकारान्ता अष्टौ काश योगेन क्षकारः अहकार चेति संकलनया एकादश मातृका संहार क्रमस्य वर्णक्रमः समित क्रमांतर्गतः। तो एवं परे च क्रमे एकैव कुल विद्या नव च वर्णा इति वर्णशक्तीनां वर्णसंख्यानां च प्राक्तनो नियमः सूर्यचन्द्राग्नीनां कलाभेदात् नाडीभेदात् च भवति इति निर्धामनीयेव परा शान्तिः। कालक्रमः तत्र क्रमकालयोः पर्यायत्वेपि न केवलं क्रमवर्णनेन कालक्रमस्य बोधो भवेत् अनादिव्यवहारे कालक्रमस्यैव चिरप्ररूढत्वात् बहुचर्चितत्वात् व्यापकत्वात् च। तत्र कलशब्दसंख्यानयोः भुवादिगणे ये सेठ धातुः कलबिलक्षेपे चुरादिगणे कलगतौ संख्याने च इत्यपि चुरादिगणे कल शब्दे इति धातु चतुष्टयस्य पंचधा अयम् अर्थः। क्षेपो ज्ञानं च संख्यानं गतिर्नाद इति क्रमात्। क्षेपः एकः ज्ञानं संख्यानं गतिः नाद कलयति कलति कलते कलयति कलयति सर्वात्मनीति कर्तरि अच प्रत्ययान्तः कल शब्दो निष्पद्यते। पुनः प्रज्ञादित्वात् अणि काल शब्द निष्पत्तिः। काल शब्दादेव अनन्तत्वात् नीपि काली शब्दोपि सिद्ध्यते। केचित्तु के स्वरूपे सुखे आसमन्तात् लाति आदत्ते गृह्णाति प्राणिसमूहम् इति कालः परमेश्वरः प्राणिसमूह आनन्दाभिमुखमेव अनुधावति इत्यनुगमात्। कल शब्दादेव टापि टाप् प्रत्यये सति कला शब्दः सा च कला सृष्टेरारंभक उपकरणम्। षडध्वसु वाच्याध्वनि प्रथमतत्त्वं कला एव तया एव तत्त्वभुवनादीनाम् आविर्भावः सा च कला मायातो जातः या सुषुप्तस्थानीयम् अणुं किंचित् कर्तृत्वेन युनक्ति। तो कलया संसार बीजमुच्छूणं लब्ध्वा नामरूपात्मकं जगत् उत्पद्यते। यतो वा मायोत्पन्ना अतः मायायामेव तस्या विकृतिः न तु जीवेणौ कलातत्त्वमेव किंचित् कर्तृत्वदायी। किंचित् कर्तृत्वदायी कलयेव विद्याराग कला नियति तत्वानि जायन्ते। कला तत्वायत्तैव सृष्टिभोक्तृभोग्य रूपा भोक्तृभोग्ययोः परस्परं सापेक्षत्वात् तयोः सममेव क्रमरहिततया सृष्टिः। तदेवं षट्त्रिंशत् तत्त्वेषु तत्त्वात्मकः कालः कलातत्त्वोत्पन्न इति नित्यकालात् भिन्नः। कालः श्रुतिपुराणादिषु अपि चर्चितः प्रसंगात् तदुक्त्वा पश्चात् तंत्रागम सम्मतस्य कालः विचारः कालस्य विचारः प्रस्तुष्यते। तत्र कालस्य युगपद क्षिप्तं चिरं चिरेण अपरम पदम अपरमिदम् इति च वर्ष्यति
नेतद्वर्त्स्यति वृत्तं तन्न वृत्तमपि वर्तत इदं न वर्तत इति कालापेक्षमेव आप्ताः यत् सर्वे ब्रुवन्ति तस्मात् ननु सर्वेषां मतः कालः। यः श्वो ह्यः सम्प्रति ह्यः श्वो अद्य सम्प्रति परुत्परारि नगतं दिवैशमः प्राप्तः सायम् इति कालवचनानि कथं युक्तानि असति काले। तो काले असति अतीव विचारः अत्र ये कस्मिंचित् ये शास्त्रस्य विधानम् अत्र सम्यक् नास्ति, किन्तु अतीव सम्यग्रीत्या कालस्य सर्वव्यापकत्वं, कालः यदि कालः न स्यात् एवं कोऽपि प्रत्येतुं न शक्यते। स विश्वकृत विश्वविदात्मनि आत्मयोनिः ज्ञः कालकालो गुणी सर्वविद्य प्रधान क्षेत्रज्ञ पतिर्गुणेशः संसार मोक्षस्त्रिबन्ध हेतुः। कूर्मपुराणे विष्णुधर्मोत्तरे ज्योतिषशास्त्रस्तु कालपरः एव। भूतानाम् अंतकृत कालः कालोन्यकलनात्मकः इति अतएव शिष्टाः पुण्याः वाचनादौ ईश्वरम् अनुस्मरन्ति सर्वेषु कालेषु समस्तदेशेषु अशेषकार्येषु तथेश्वरेश्वरः। सर्वैः स्वरूपैर्भगवाननादिमान् ममास्तु माङ्गल्यविवित्तये हरिः। श्री किं वर्तते बॉबी भट्ट जी? जी तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेङ्ग्रियुगं स्मरामि। तो लक्ष्मी तर्हि एव लक्ष्मीपदे लक्ष्मीपदेः अङ्घ्रिस्मरणेन किं भवति? कालस्य, यतो हि भगवान् कालात्मकः, अतएव भगवतः कालात्मनः भगवतः स्मरणेनैव सर्वेपि विद्याबलं योगबलं लग्नं दिनं तत्सर्वं अनुकूलं भवति। जी। एतेन कालस्य स्वरूपलक्षणे स्मृतिपुराणे इतिहासादि प्रसिद्धे कीर्तिते। अथ इदानीं कुलक्रमदर्शनकालस्वरूपं स्थालीपुलाकन्यायेन। ये तो लौकिकां श्रुति स्मृति इतिहास पुराणादिषु कालस्य कालः कीदृशः वर्तते इति एतावता प्रोक्तम्। इदानीं कालः आगमशास्त्रे कालस्य आगमशास्त्रे कालेन किं कालस्य ग्रहणं कथं भवति तदुच्यते। कालस्य स्वरूपलक्षणे कुलक्रमदर्शन उक्त कालस्वरूपं स्थालीपुलाकन्यायेन उच्यते। एकस्तु कालः भवति 37 तत्त्वेषु अन्तर्भूतः कालः। क्षेपो ज्ञानं च संख्यानं गतिर्नाद इति कालतन्त्रालोके कालस्य पंचधा व्युत्पत्तिः वर्तते। स्वात्मनो भेदनं क्षेपः, भेदितस्य विकल्पनं, ज्ञानं विकल्पः, संख्यानम् अन्यतो व्यतिभेदनात्, गतिः स्वरूपा अरोहित्वं, प्रतिबिम्बवदेव यत् नादः स्वात्मपरामर्श शेषता तद विलोपनात्। एवं कालस्य कल इति धातोः पंचधा अर्थः क्रियते। तो कालः अस्मिन् स्त्री प्रत्यये कृते सति काली शक्तिः इति पदं निष्पद्यते। पूर्वोक्त क्षेपादि पंचविधकलनां कुर्वती स्वातन्त्र्यात्मिका काली शक्तिः दर्शनान्तर प्रसिद्ध परतत्व ब्रह्म नारायणादि संज्ञावत् दर्शने अत्र आद्या मूलभूता। अद्य अस्मिन् दर्शने आद्यायाः स्तुतिपरोऽयं ग्रन्थः। अतएव अत्र दर्शने कालक्रमदर्शने अस्याः एव परदेवतायाः उपासना। प्रायशः तत्र कालसंकर्षिणी इति पदं तन्त्रेषु बहुधा उपलभ्यते। कालसंकर्षिणी तद यथा कुलं सामर्थ्यम ऊर्मि हृदयं सारः स्पंद विभूतिः चितिः चैतन्यं सरसोदिता परावाक् स्वातंत्र्यं त्रिशिका कर्षणी चंडी वाणी भोगः दृक् नित्या कर्तृत्वं स्फुरत्ता विश्रांतिः हृदप्रतिभा प्राणनाशक्तिः उद्यमः स्फूर्तिः ओजः बलं कला अहंता इत्यादयः काली शक्तेः पर्यायाः सन्ति। तो तस्याः एव आद्यायाः भेदोपभेदाः। तस्य पूर्वोक्त विषयेण विशिष्टा काली एका द्वयापि विश्व प्रकाशन संरक्षण स्वात्मनि विमर्शन रूपा परापरा अपरा त्रिधा विद्यमान विश्वनानात्वात् स्वस्याः नानात्वम् अंगीकरोति। विश्वनानात्वात् तत्र
एकैवाहं किं वर्तते चड्याम्, एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येता दुष्टमय्येव विशन्त्यो मद्विभूतया। तो एवं एका एव सती सा एव सती विश्वतादात्म्येन यद्वा विश्वव्यापार विश्वनानात्वात् स्वस्याः नानात्वम् अंगीकरोति। तत्र मृगेन्द्रतन्त्रादौ परमेश्वरस्य स्वातन्त्र्यशक्तिरेव ज्ञानेच्छा क्रिया चित्परा वामा ज्येष्ठारौद्रियम्बिका इति आकारेण प्रसरति। तो तासां शक्तीनाम् अन्योन्यभेदः नास्ति और तासां शक्तीनां मुख्य स्वातंत्र्य शक्त्या सह अपि भेदः नास्ति। एवं वस्तुतः यत् अद्वैतम् ईश्वराद्वैतं वस्तुतः भगवत्या उपासनया एव अनुभूयते। अद्वैतम् एव अद्वैतं परमार्थत्व। अत्र क्रमाणां सृष्टि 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 श्रीसंहार सृष्टि तुरीय सृष्टि इत्यादि क्रमेण 12 अपि ज्ञातव्या। अत्र 12 श्लोकाः भवन्ति। अग्रे तस्य उदाहरणं दीयते क्रमस्तोत्रस्य। तो 12 विधानां स्वरूपानुगमः कृतस्तन्त्रसारे चतुर्थे आनिके संविद पूर्वमन्तरेण भावं कलयति ततो बहिरपि स्फुटतया कलयति तत्रैव रक्तिमयतया गृहीत्वा ततस्तमेव भावम अंतरुपसंजिहीर्षया कलयति। अर्थात ये सृष्टि स्थिति संहार और तुरीय, तो तुरीय अन्वयेन यतो हि सृष्टि इत्यस्मिन् तुरीयं न भवति और सृष्टि और स्थिति और सृष्टि संहार सृष्टि तुरीयम् एवं सृष्टि स्थिति संहार स्थिति तुरीय एवं 12 विधा शक्तयः भवन्ति। आसामपि क्रमवीरावली स्तोत्रे ये क्रमवीरावली स्तोत्रं केषाञ्चित् मते माहेश्वराभिनवगुप्त कृतिः वर्तते, केषाञ्चित् मते आगमशास्त्रम् एव। ये स्वच्छन्दतन्त्रादौ यद्वा अन्यस्मिन् कस्मिन् तन्त्रे अस्य उल्लेखः वर्तते। तस्यापि केचन अस्मिन् 10 श्लोकाः अस्यैव क्रमस्तोत्रपराः सन्ति। परतत्त्वात्मकं कालीतत्त्वं लिंगातीतं। कालीति स्त्रीलिंग शब्देन कालीतत्त्वस्य स्त्रीलिंगत्वं लोके व्यवह्रियते, किन्तु परतत्त्वात्मिके पूर्णे वस्तुनिलिंग प्रयुक्त व्यवहारः लिंग प्रयुक्त व्यवहारः साधकरुच्यानुसारं कल्पित एव न तु वास्तविकः। लिंग प्रयोग व्यवहारः तत्रापि सहस्रनामसु ललिता सहस्रनामसु अपि वरिवस्या रहस्यकारेण तत्र भास्करानन्दनाथेन अपि केषाञ्चित् नाम्नां स्त्रीलिंगान्तं केषाञ्चित् पुल्लिंगान्तं केषाञ्चित् नपुंसकलिंगान्तम् इति कृत्वा भगवती स्वतः चित्शक्तिः स्वयं लिंगत्रयातीता भवति। तस्याः स्त्रीलिंगत्वं प्रायशः लिंग प्रयुक्त व्यवहारः साधकरुच्यनुसारम् एव कल्पितम् न तु वास्तविकः। ब्रह्म विष्णु रुद्र सूर्य गणपति शक्ति इत्यादिषु तत्र अस्मिन्नपि वर्तते महाखोडान्यासस्य चित् पुंरूपं वा स्मरेत् देवीं स्त्रीरूपं वा विचिन्तयेत् अथवा निष्कलं ध्यायेत् सच्चिदानन्दलक्षणम्। एवं स्त्री पुं नपुंसक इत्यादि व्यवहारः साधकस्य रुच्यनुसारेणैव भवति न तु वास्तविकं। ब्रह्म विष्णु रुद्र सूर्य गणपति शक्ति इत्यादि शब्देषु तत्तद्लिंग प्रयोगो भावनाकृत एव। चिदगगनचन्द्रिकोक्त पद्येपि परतत्त्वात्मक काली तत्त्वस्य त्रिलिंगतां निषिध्य लिंगत्रय प्रतिस्फुरण सामर्थ्यम् इति तस्या एव इति शक्ति संबोधन पुरस्सरं प्रतिपादितम्। न त्वमम्ब पुरुषो न चांगना चित्स्वरूपिणि न षण्ढतापि ते नापि भर्तुरपि ते त्रिलिंगतां त्वां विना न तदपि स्फुरेत् त्रयम्। यथा प्रथम उत्तम मध्यम पुरुषाणाम आमर्धम विना त्रयाणाम एव स्फुरणं न भवति, एवं एव स्त्री पुं नपुंसक और पुल्लिंगानाम अपि त्वां विना त्रयाणां स्फुरणा न भवति। नेयं योषिन्नपुमान्न षण्ढो न जडः स्मृतः तथापि कल्पवल्लीवत् स्त्री शब्देन च युज्यते। स्त्री शब्दः मात्सल्यादि मात्सल्य कारुण्य किं कोमल भावानाम् अधिष्ठात्रीत्वेन भगवत्याः तत्र मातुः एव तत्र प्रायशः
उपास्यत्वं विद्यते। काली देव्या उपासका एव कौलपदेन विधीयन्ते। श्रीकाली उपासका ते ये च तत्कुलं परिकीर्तितम्। ये शक्ति समागम तंत्रे प्रायशः अत्र कौलपदेन काल्युपासका कौलाः। अकुलं शिव इत्युक्तं कुलं शक्तिः प्रकीर्तिता इति कुलार्णवात् कुलम् इति शक्तेः संज्ञा। शक्तिसंगमवचनात् तु शक्तेरुपासनमपि कुलपदेन गृह्यत इति प्रमीयते। तो अर्थात कुल इति पदेन केवलं शक्त्युपासकाः येभ्यः शिवः बहु न सत्क्रियते। भिक्षुं कपालिनमवास समद्वितीयं पूर्वं करग्रहणमङ्गलतो भवत्या शम्भुं क एव बुबुधे गिरिजा गिरिजा एकः अपरः अपि वर्तते। शिवस्थाया शक्ते तदिदमखिलं ते विलसितम्। हरिं शूलप्रोतं हाजी हरिं शूलप्रो यद गमयत अंसाभरणताम् विधेर्मुंडम हित्वा यदकुरुत पात्रं करतले अलंचक्रे कंठम स्वयमपि गरलेन गिरिशः शिवस्थाया शक्तेः तदिदमखिलं ते विलसितम्। अर्थात शक्ति जी शक्ति प्राधान्येन एव कौलाः भगवतीं आरिराधिषन्ति। कुलं च परमेशस्य शक्तिः सामर्थ्यं मृदुता स्वातन्त्र्यमोजो वीर्यं च पिण्डः संवित् शरीरकम्। तो तत्र जयरथादिभ्यः भास्कररायेणापि अर्थाः कुलशब्दस्य ललितासहस्रनाम सूत्रव्याख्यानां तत्र वर्तते। कुलकुण्डालया कौलं कौलो मार्गतत्परसेविता इत्यादिषु कुलं सजातीय समूहः सचैक ज्ञान विषय स्वरूप जात्यापन्न ज्ञातृज्ञेय ज्ञानत्रयात्मकं घटमहं जानामि इत्येव ज्ञानाकारात् ज्ञानभासनायाम् अनुव्यवसायापेक्षायां दीपभासनाय दीपान्तरापेक्षापत्तिः। उक्तं च भगवत्पादैः जानामीति तमेव भान्तमनुभाति तत्समस्तं जगद्दक्षिणामूर्ति सूत्रे ततश्च त्रिपुटी कुलमित्यो इत्युच्यते। तदुक्तं चिदगनचन्द्रिकायां द्वितीये विमर्शे मेयमानमिति लक्षणं कुलं प्रान्ततो व्रजति यत्र विश्रमम् ऊर्ध्वाधरभावेन विद्यमानेषु स्वच्छन्दसंग्रहादौ प्रपञ्चितेषु 32 पदमेषु सर्वाधस्तनं पदमं त्रिपुटी सम्बन्धाभावात् अकुलं उच्यते। द्विप्रकारः भवति, एकस्तु कुलसहस्रारम् अपरः भवति अकुलसहस्रारम्। तो अधस्तनीयं अकुलसहस्रारं भवति कुलोत्तीर्णत्वात्। सर्वाधस्तनं पदमं त्रिपुटी सम्बन्धाभावात् अकुलम् उच्यते। अर्थात त्रिपुट्याम अवच्छिन्नः भवति कुलं, त्रिपुटी अनवच्छिन्नं भवति अकुलं। तदुपरि स्थानानि कुलसम्बन्धीनि यदवाक्कुः पृथिवी तत्त्वं लीयते यत्र तत्कुलमाधारचक्रं तत्सम्बन्धात् लक्षणायाः सुषुम्ना मार्गे। तो एवं कुलपदस्य अत्र विवेचनं वरिष्यते। आम्नाय इति उपासकानां रुचिवैचित्र्येण मंत्रशास्त्रे तंत्रागमांगमये आम्नायाः षट् स्वीक्रियन्ते। तो पूर्व पश्चिम दक्षिणोत्तर ऊर्ध्व अनुत्तर भेदात् षडाम्नायाः भवन्ति। सर्वा अपि काली तारादि विद्या आम्नाय क्रमे विभक्ताः। तत्र काली महाकाल्योस्तु उत्तराम्नाये समावेशः। उत्तराम्नायस्य ऊर्ध्वाम्नाय पदेनापि प्रसिद्धिर्लोके। केषाञ्चित् मते ऊर्ध्वाम्नायः भवति काश्यां यत्र सुमेरु काशी एव ऊर्ध्वाम्नायः, किन्तु केषाञ्चित् मते उत्तराम्नायस्य उत्तरस्याप्यनुत्तरं तत्र अस्य उत्तरपदस्य उत्तरपदार्थं विवेचयता महेश्वराभिनवगुप्तेन उत्तरपदस्य ऊर्ध्व इत्यपि अर्थः कृतः। उत्तराम्नाय पदस्य ऊर्ध्वाम्नाय पदेनापि प्रसिद्धिर्भवति। दशमहाविद्यासु प्रथमा काली तथा भैरवी इति तस्या भैरवो महाकाल इति प्रसिद्धिः। चिदगगनचन्द्रिका ग्रन्थः अच्छा ये तो क्रमकुलदर्शनम् अस्यापि किमपि
विवेचनमग्रे भविष्यति। इदानीं मूलं ग्रन्थम् अनुसरामः। ये कंठस्थम जातम बॉबी भट्ट जी, क्षीरोदम पौर्णमासी जी स्वामी चरण। शाव्यदम। क्षीरोदं पौडमासी शशिधर इवयः प्रस्फुरन् निस्तरङ्गं चिद्व्योमस्फारनादं रुचिविसरलसद्बिन्दुवक्त्रोर्मिमालम् आद्यस्पन्दस्वरूप प्रथयति सकृदोङ्कारशुण्डः क्रियादिग्दन्तास्योऽयं हठाद्यप्रदः तु दुरितं शक्तिजन्मा गणेशः। या कालं कलयन्ति कामपुरतः संकर्षयन्ति स्त। ये मिश्रमाभागेन अस्य अतीव रमणीय व्याख्या। एकेन दक्षिणीयेन अपि कृतम् अग्निहोत्री इति महाभागेन, किन्तु तत्र अस्य प्रतिपाद्यः गणेशः पृथ्वीतत्त्वात् प्राधान्येन, अस्य छन्दस्य पृथ्वीतत्त्वप्राधान्येन अस्य अर्थः कृतः। तच्च अतीव बहु प्रगल्भः वर्तते। परमशाक्तः श्रीकालिदास आद्यायाः सरहस्य निर्देशां स्तुतिमाचरिष्यन् विघ्नविघाताय तस्याः प्रियसुतं गणेशं माद्यस्पन्दस्वरूपारूपकेण ध्यात्वा दुरितप्रशमं प्रार्थयते। क्षीरोदम् इति सशक्तिजन्मा देवी पुत्रो गणेशः प्रसिद्धो देवः। किंच शक्तिजन्मा आद्यस्पन्दरूप इच्छाशक्तिजन्म। गणेशस्य गणेशो गणस्य कर्णचक्रेशस्य। गण नाम कर्णं ज्ञानेन्द्रिय कर्णेन्द्रियाणि ज्ञानेन्द्रिय कर्मेन्द्रियाणि तस्य चक्रस्य मनबुद्धि त्याहत्य 12 गणानाम् ईश्वरः पतिः अहंकार रूपः प्रभु। अत्र अहंकार नाम ये गणेशो ये क्षेत्रज्ञ रूप क्षेत्रज्ञ अहंकार भवति तद्रूपः प्रभुः। स्पष्टं चेदं षष्ठ पद्यस्य व्याख्यावसरे तंत्रालोके प्रथमाहनिके आद्यस्पंद स्वरूप आद्यस्पंद कार्यत्वात् तत्स्वरूपः। अच्छा, ये आद्यस्पंदः जातः। इदानीं ओंकार शुंडः। ओंकार एव कुंडलीकृता शुंडा तस्य स तथा भूत। ओंकार लिप्यक्षरानुरोधेन ओंकारे शुंडत्रयं भवति। एकः उपरि गच्छति, एकः अधः शुंडः, तृतीयः पृष्ठशुंडः। एवं ओंकार लिप्यक्षरे ओंकार शुंडः। यदानीं भगवतः गणेशस्य शुंडः उपरि भवति तदानीम् अकारः, अधस्तः लम्बायमानः उकारः, पृष्ठे सति भवति मकारः। ओंकार शुंडः ओंकार एव कुंडलीकृता शुंडा यस्य स तथा भूतः। क्रियादृक् क्रिया ज्ञान शक्ति संपन्नः। दन्त्यास्यो दन्त्या वर्णा आस्यं यस्य सः। आस्य भवत् दन्तस्थानत्वेन दन्त्यवर्णानाम् आस्य सम्भत्वेन आस्यारोपः। और देवपक्षे हस्तिमुखः। देवमुखे हस्तिमुखः। यह निस्तरंगम क्षीरोदम प्रस्फुरत पौर्णमासी शशधर इव। तो पौर्णमासी चंद्रमसः यथा पौर्णमासी चंद्रः प्रस्फुरति, और पौर्णमासी शशधर इव यः निस्तरंगम क्षीरोदम प्रस्फुरत। क्षीरसागरे तरंग यदानीं संपूर्णं तद्भवति स्फुरता युक्तः भवति गर्हितः। स्फुरन् यदानीं शान्तः भवति प्रशस्तः। एवं शान्तः यत् चिदम्बुधिः, ये अत्र क्षीरोदम् इति चित्सागरम् अपेक्षा क्षीरोदम्। तस्मिन् यावत् सशिक्षोन्मेषादि तरङ्गाणाम् उद्भवः न भवति तावत् निस्तरङ्गत्वम्। तस्मिन्
प्रस्फुरत पौर्णमासी शशधर इव पूर्णमास्यां यथा चंद्रमा उदयति तादृशम् अतीव भ्राजमानः तत्र आसीत् ज्योति चंद्रमा ज्योतिषु प्रशस्ता ज्योतिषु तद्वत् भगवान गणेशः चंद्रमावत् अतीव द्योतमानः तथा भूतः क्रियादिक ज्ञान क्रिया शक्ति संपन्नः। क्रियादृक् एक साधारणतया क्रियादृक् नाम क्रियां पश्यतः दृष्टा स्वरूपः किंतु अत्र क्रिया और ज्ञान शक्ति संपन्नः इत्यर्थः। दन्त्यास्यो दन्त्यावर्णाः आस्यं यस्य आस्य भवत् दन्तस्थानत्वेन दन्त्यवर्णानाम् आस्य संबंधित्वेन अस्य आस्यत्वारोपः। देवपक्षे हस्तिमुखः और पारमार्थिके दन्त्यावर्ण तवरगस्य यह निस्तरंगं क्षीरोदं प्रस्फुरन् पौर्णमासी शशधर इव रुचि विसरलसद् बिन्दुवक्त्रोर्मिमालं रुचीनां कान्तीनां विसरेण प्रसरेण ललन्ति ये बिन्दवः एव वक्त्रा उर्मयः तासां मालायुतं स्फुरनादं प्रवृद्धघोषं सकृत प्रथयति समुच्छलयति। तत्र सकृत प्रथयति इत्यनेनापि नादस्य निरपेक्षतवत्वात् स्वरसतोपि नदमानत्वं सूच्यते। अम्बितमे नदीतमे देवीतमे इत्यादिवत् तत्र स्फुरत् स्फारनादं प्रवृद्धघोषं सकृत प्रथयति तत्र समुच्छलयति नादे यतोहि केन तत्र विरामः न भवति यतोहि पुनः तस्य किं भवेत् पुनः प्रथा स्यात् अतएव सकृत प्रथयति समुच्छलयति। अत्र निस्तरंगम् इति स्फारनादम् इति रुचिविसरेण रुचिविसर इत्यादि रूपेण समुद्र साधारण विशेषण त्रयेण चिद्व्योम्नः समुद्रत्वं व्यज्यते। चिदाकाश एव समुद्रम् तत्र किन्तु उपमे समुद्र साधारण विशेषत्रयेण एक नादः रुचिविसरत् इत्यादि रूपेण निस्तरंगत्व रूपेण और स्फारनाद इति रूपेण इति लक्षणत्रयाणां सामान्यात् चिद्व्योम एव समुद्रः। क्षीर क्षीर चिद्व्योम क्षीर समुद्रः चिद्व्योम स्फारनाद बन्धुवक्त्रोन्मादं पौर्णम क्षीरोदम क्षीरोदम अस्मिन् श्लोके क्षीरोदम इति अस्य विशेषणं चिद्व्योम एव। यह निस्तरंगम अच्छा स्फारनाद सकृत प्रथयति अत्र निस्तरंगम इति स्फारनादम इति रुचिविसर इत्यादिभिः त्रिभिः सामान्यत्वेन लक्षण सामान्यत्वेन चिद्व्योम्नः समुद्रत्वं व्यज्यते। सोऽयं गणेशो हठाद्वः युष्माकं वक्त्रीणां प्रतिपत्रीणां च दुरितं पापं शमयतु इत्यर्थः। अत्र संक्षेपेण अयम् आगमिकी प्रक्रिया अनुसंधेया। चिद्रूपायाः परस्याः संविदः आद्यस्पन्दः इच्छाशक्तिरूपः तस्याश्च कार्यम् अहंकारो जगत्सृष्टा स एव ब्रह्मत्वेन पुराणादौ प्रसिद्धः मनोमतिर्महान् ब्रह्म इति च अत्र अहंकार इत्यनेन पराहंता इत्यस्यैव ग्रहणं स्यात्। ये मन बुद्धि अहंकार इत्यादि अंतःकरण चतुष्टय अंतर्वर्ती अहंकार अत्र नाभिप्रेत तस्य तु तमोगुण प्रधानत्वात् तस्य नास्ति एव जगत् कर्तृत्वम्। अहंकार इत्यनेन क्षेत्रज्ञः यद्वा पराहंता एव अत्र प्रतिपाद्यते। स एव ब्रह्मत्वेन पुराणादौ प्रसिद्धः मनो मतिर्महान् ब्रह्म इति दर्शनेषु स च ज्ञानशक्ति क्रियाशक्ति रूप शक्तिद्वय संपन्नः। एतद् शक्तिद्वयाभावे सृष्टत्वा संभवात्। ततश्च समुत्पन्नः ओंकारो यतः शब्दार्थो शब्द अर्थ उभय सृष्टि ओंकारः अपि शब्दात्मकः ओंकारः शब्द ब्रह्म भवति और अर्थात्मकः भवति अर्थात्मको अहंकारः अर्थात्मकः ओंकारः भवति ब्रह्म एव। शब्द ब्रह्मणे निष्णात परब्रह्मादि गच्छति यद्वा अविधानाविधेययोः अविनाभावात् अविधानाविधेययोः
ऐक्यात् तत्र भवति प्रणव एव। उक्तं जन्यत्र योगशास्त्रे वर्तते तस्य वाचकः प्रणवः तज्जवस्तदर्थभावनं ततश्च समुत्पन्न ओंकारो यतः शब्दार्थो भयसृष्टिः ओंकारस्य सर्वबीजत्वं च श्रुत्यादि सम्मतमेव। सोऽपि च कार्यस्य कारणजातीयत्वात् ज्ञानक्रियाशक्ति संपन्न एव। अकारस्यापि कार्यकारणयो तत्र जातिवत् तस्यापि ज्ञानक्रिया शक्तिशबलितम् एव भवति प्रणवस्य ओंकारस्य। ततश्च आस्येदन्त्यावरणा प्रागुत्पन्ना पश्चात् ओष्ठादयः। कंठ्यादयस्तु वर्णाः प्रागुत्पन्ना नापि नास्य भवा इति न दोषः। तो आस्येदन्त्यावरणाः प्रागुत्पन्नाः पश्चात् ओष्ठादयः। आदौ कंठ्याः तदनन्तरं ये दन्त्याः लृतुलसादिनाम् और तदनन्तरं औष्ठ्यादयः पश्चात् उत्पन्ना अतएव आस्य भवा इति न दोषः। दन्ति आस्योऽयम् अहंकार रूपस्य गणेशस्य चिदिव्योमिनी च ओंकार समुत्पादक्रमेण शब्दार्थो भयात्मक जगत सर्जनम् एव च चिदिव्योम्नो निस्तरंगस्य समुच्छलयितृत्वम् इति विविध शब्दोत्पादनेन च स्फार नादत्व संपादनम् इति। स्फारनादत्व संपादनम् इति गणेशस्य प्रशस्ति। अधेदानीं सर्वदेवेषु शास्त्रानुसारं प्रथमवन्द्यं गणेशं रूपध्यान पुरस्सरं विघ्न विघाताय संप्रार्थ्य प्रवक्तृप्रतिपत्रीणां सन्मार्गालोकनाय तामसीं चित्तवृत्तिं व्यपनेतुं शिवं प्रार्थ्यते। स्थूलं सूक्ष्मं परं च त्रिविधमिह जगत्यत्प्रथा वेशसिद्ध्याः। पठ्यताम् ओ भवि भट्जी। जी स्वामी जी। स्थूलं सूक्ष्मं परं च त्रिविधमिह जगत्यत्प्रथावेश सिद्ध्या युक्तं सत्ता यदीया स्फुरति च परतः युक्तं सत्ता यदीया स्फुरति च परतः स्वप्रथैक स्वभावा भामूर्तिं यं विमर्श क्रियमनुपतिता लक्ष्यते लोकवृत्तिः सन्मार्गालोकनाय व्यपनयतु स वस्तामसीं वृत्तिमीशः। इदानीं विघ्न विघाताय गणनाथं स्तुत्वा तदनन्तरं परमेश्वरं शिवः प्रार्थ्यते। किमर्थं? सन्मार्गालोकनाय। सन्मार्गे यत् सदसद्विवेक अविवेकजन्यं या किं भवति तामसी वृत्तिः। तामसी वृत्तिः अयथावत् प्रजानाति ये सा भवति तामसी वृत्तिः। तो यावत् सा तामसी वृत्तिः वर्तते तावत् सन्मार्गः सम्यक् द्रष्टुं न शक्यते। तो स शिवः वह भवदादीनाम् अत्र भवदादीनां प्रवक्तृप्रतिपत्रीणाम् इति उभयोः एव अत्र उल्लेखः भवति। अध्येतॄणाम् अध्यापकानां च तामसीं वृत्तिं व्यपनयतु। किमर्थं? सन्मार्गालोकनाय। कीदृशः ईशः स्थूलं सूक्ष्मं परं च त्रिविधमिह यत् जगत्प्रथावेशसिद्ध्या युक्तं जगतः स्थूल सूक्ष्म पर कारण इति त्रिविधस्य जगतः प्रथा आवेशसिद्ध्या तं प्रथयति विस्तारयति तं प्रविशति अंतर्यामी रूपेण प्रविश्यति। युक्तं सत्ता यदीया यस्य सत्ता सदैव युक्ता आवेश प्रथा आवेश रूपेण या आवेश रूपेण यस्य सत्ता स्फुरति च परतः स्वप्रथैक स्वभाव। स्वप्रथा तत्र प्रथा अन्य अनपेक्षेनैव यस्य प्रथनं भवति।
भामूर्तिः स्वप्रकाशात्मकः शिवः तस्य प्रकाशाय अन्यत् किमपि प्रकाशान्तरस्य विपेक्षा न भवति। भामूर्तिं तं विमर्शक्रियमनुपतिता विमर्शक्रियया यः लक्ष्यते लोकवृत्तिः सन्मात्रावलोकनाय स ईशः वह भवतां तामसी वृत्तिं व्यपनयतु। अब यह स्थूलम भूगिरि समुद्रादिकं सूक्ष्म तन्मात्र रूपम अत्र भूगिरि समुद्रादिकं अनेन पंचभूतात्मकं स्थूलं स्थूलं जगत् सूक्ष्मं जगत् एकैकस्य भूमि इत्यादीनां पंचचतुर्त्री एक कृत्वा गुणात्मकम् भूतैर्महद्भिर्यैमा पुरो विभुर् निर्माय शेते यदमूषु पूरुष भुंक्ते गुणानुकूलश षोडशात्मकः सोलंकृशिष्ट भगवान् वचांसि मे। अत्र श्रीमद्भागवते अस्यैव श्लोकस्य आशयः निगुम्भितं वर्तते। प्रकाशः तस्य आवेश त्रिविधे जगति संबन्धः तेन सिद्ध्या युक्तं सिद्धम् इत्यर्थः। तथा च श्रुतिः तमेव भान्तम् अनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। तत्र भामूर्ति इति पदेन तत्र अनुकृति इत्यस्मिन् सूर्य चंद्र यच्चंद्रमसि यत्तत्ते यदादित्यगतं तेज यदादित्यगतं तेजः चंद्रमा जगद्भासयते खलु यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि माम्। तत्तेजो विद्धि माम्। तत्र भामूर्ति इत्यनेन भामूर्तिः तत्र एतेषामपि प्रकाशकत्वात् भामूर्तिः। एवं भूतापि यदीशा अच्छा तमेव भान किंच स्वप्रथैक स्वभावा स्वेन स्वस्य प्रथा स्वप्रथा तन्मात्र स्वभावा स्वयं प्रकाश ज्ञान रूप इत्यावत् स्वप्रकाशात्मकः एवं भूतापि यदीया यस्य शिवस्य इयं सत्ता परतः शास्त्रानुमानादि प्रमाणतः स्फुरति स्वतः स्वतः स्वप्रकाशात्मकत्वात् स्वसंवेद्यत्वात् तु अस्ति परमेश्वरस्य स्वप्रकाशात्मकत्वं किन्तु शास्त्र प्रमाणेन अपि तस्य सत्ता सिद्ध्यति। यतो हि शास्त्राणाम् अपि आगमशास्त्रं वा स्यात् निगमशास्त्रं वा स्यात् तस्यैव ज्ञानभूताः तस्यैव शास्त्राणि तस्यैव निर्मितानि यद्वा तस्यैव सहज ज्ञानरूपाणि शास्त्राणि तेभ्यः अपि परमेश्वरस्य भारूपत्वम् एव सिद्ध्यति। अतएव अत्र श्रुतयः उदाहृता तमेव भान्तमनुभाति सर्वम् और द्वितीयं स्मृतिभ्यः अपि एवं ज्ञायते ज्ञानपूर्वको अहमित्यनुसन्धानपूर्वकश्चेति भावः सैव अहमित्यात्मानम् अनुसन्धाय विमर्शक्रिया भामूर्तिं ज्ञानस्वरूपं विमर्शक्रियं विमर्शः अहम् इत्यात्मानुसन्धानं सैव क्रिया यस्य तं तथा भूतम् विमर्शक्रियम् अनुपतिताः विमर्शक्रियः यस्य विमर्शक्रियः तत्र यः शिवसद्भाव शिवः यथा स्वात्मानम् आत्मनः शिवत्वम् अभ्युपगच्छति विमृशति सा भवति परमेश्वरस्य विमर्शशक्ति सा च परमेश्वर अविनाभावभूता तस्याः असदि परमेश्वरः लोष्टवत् जडस्यात् कोऽहम् इत्यपि तस्मै अहं शिवः इत्यपि स्फुरणा परमेश्वरे न स्यात्। अतएव विमर्श क्रियः तम अनुपतिता लोकवृत्तिः लक्ष्यते लोकवृत्तिः अपि लक्ष्यते। लोकवृत्तिः नाम इदानीमपि सन्मार्ग लोकवृत्तिः इदानीं लोकेपि सर्वो जनाः अहमस्मीत्येव प्रत्येति नाहमस्मीति न कस्यापि प्रत्ययः भवति। अतएव विमर्शक्रियम् अनुपतिता लोकवृत्तिः लक्ष्यते उतैनं गोपादृशन दृशन्नोदाहार्यः सदृष्टो मृळयाति नः सर्वेषाम् आब्रह्मस्तम्भपर्यन्तानाम् अहमहं तस्ति स्फुरणा भवति। बाल्यादिषु जागृता तथा सर्वावस्थास्वपि व्यावृत्तासु अनुमर्तमानम् अहमित्यन्तः स्फुरन्तः अन्तःकरणे अहमहम् इति स्फुरणारूपेण तस्यैव परमेश्वरस्य या विमर्शक्रिया तस्याः एव विमर्शक्रियायाः अनुवर्तनम् इदानीमपि भवति। विमर्शक्रियायाः अनुवर्तनं तद् शिवदृष्टि इत्यस्मिन् प्रोक्तं सोमानन्दनाथेन
ज्ञानेच्छा क्रियाणाम् ऐकलौल्यं भवति। इदानीमपि ज्ञानेच्छा क्रियाणाम् ऐकलौल्यं भवति। तत्र किं लिखितं दरदर्शने स्वेच्छाया प्रथमा त्रुटिः। इच्छाया प्रथमा त्रुटिः, यथा इच्छाया प्रथमा त्रुटिः तथैव विमर्शात्मिका विमर्शशक्त्याः अपि विमर्शशक्तेरपि प्रथमा त्रुटिः इदानीमपि योगिभिः ये दीक्षितैः ये अस्मिन् वर्तमनि दीक्षिताः सन्ति तेभ्यः तेभ्यः तेषां बोधगम्यः तेभ्यः भावयितुं शक्यते। अनुपतिता लक्ष्यते लोकवृत्तिः, लोकानां लोकवृत्तिः अपि एवं दृशा अहमहम् इति स्फुरणा सर्वेषां हृदये भवति। तेनैव सर्वो जना अहमस्मीत्येव प्रत्येति नाहमस्मि इति न कस्यापि प्रत्ययः भवति। बौद्धानां स्यात् चेत् बौद्धानामपि तत्र अहमर्थः भवत्येव। कथं भवति? बौद्धैः एकान्ततः बौद्धापि अहं नाहमस्मि इति प्रत्ययः बौद्धानामपि न भवति। नो चेत् शून्यस्य साक्षित्वाभावात् शून्यम् अस्ति न वा इत्यपि कस्य प्रत्ययः स्यात्। तो तत्र बौद्धानाम् आभूतसम्प्लवः नाम कश्चित् अहमर्थः परिकल्प्यते। तेन अहमर्थेन शून्यस्य शून्यत्वं च विचार्यते, अनुभूयते। तो बौद्धादयः अपि नाहमस्मि इति प्रत्येतुं न शक्नुवन्ति। तेन भौतेन किं वाच्यं प्रश्नेऽस्मिन् को भवान् इति। लक्ष्यते लोकवृत्तिः स ईशः। अच्छा, ज्ञानपूर्वको अहम् इत्यनुसन्धानपूर्वक कश्च इति भावः। स ईशः सन्मार्ग आलोकनाय सन्मार्गस्य आगमोगतस्य कल्याणमार्गस्य कुलमार्गस्य वा आलोकनाय वा प्रत्यासत्या वक्तॄणां प्रतिवक्तॄणां च तामसीं तमो बहुलाम्। अत्र प्रत्यासक्ति द्विप्रकारः भवति। एकस्य व्यामोहे अपगते अपरस्यापि व्यामोहः अपगच्छति। एके व्यामुग्धे अन्यः अपि व्यामुग्धः भवति। तत्र प्रत्यासत्या वक्तॄणां प्रतिवक्तॄणां च तामसी तमो बहुलां चित्तवृत्तिं व्यपनयतु। अध्येत्री तत्र प्रमातृजन्य यः संशयः विपर्ययः भवति, प्रमाणजन्य संशय विपर्ययः भवति, तत् एतेषां यदि एकः तर्हि एव प्रोक्तं गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयः। तो सा विमर्शवृत्तिः विमर्शक्रियः भगवान् ईशः सन्मार्गालोकनाय तामसीं वृत्तिं व्यपनयतु। अत्र मन्ये अस्य टीकाकारेण मिश्रमहाभागेन प्रत्यासत्या प्रवक्तॄणां प्रतिपत्तॄणां च तामसीं तमोबहुलां वृत्तिं व्यपनयतु। वृत्तिं चित्तवृत्तिं व्यपनयतु। एतद् ग्रन्थाध्ययनजन्य ज्ञानप्रकाशे तन्मार्ग आवरगम् अज्ञानं तमः दूरीकरोतु इति। दूरीकरोतु व्यपनयतु। एतद् ग्रन्थाध्ययनजन्य ज्ञानप्रकाशे, ज्ञानस्य प्रकाशः यदि गुरुणा स्पष्ट किमपि स्पष्टं वक्तुरेव तज्जाड्यं यत्र श्रुता न बुध्यते। यदि गुरुणा स्वयं न ज्ञातं तो तर्हि श्रोतृभिः अपि तत् वक्तुरेव जाड्यं भवति। यदि श्रोतरि प्रतिपत्तॄणां प्रतिपत्तिजन्यः संशयः विपर्ययः वा प्रवक्तॄणां अभिव्यक्तिजन्य संशय विपर्ययः वा भवति तामसवृत्त्याः वृत्तिं चित्तवृत्तिं व्यपनयतु। एतद् ग्रन्थाध्ययनजन्य ज्ञानप्रकाशे सन्मार्गावरणकम् अज्ञानं तमः दूरीकरोतु। ते नमस्कार्याञ्चाशि स्वभावोक्तिः पराक्रमः इत्यादि स्तुतिलक्षणान् अनुसृत्य इहापि तामसीं वृत्तिं व्यपनयतु इति याञ्चा क्रियते। कुलमार्गस्य प्रशंसा च तन्त्रालोके प्रथमाहनिको उद्धृता सार्धपद्यरूपतया उक्त्यावसीयते। नभस्थिताया तारा यथा तारा न भ्राजन्ते रवौ स्थिते। एवं सिद्धान्ततन्त्राणि न भान्ति कुलागमे। तस्मात् कुलाधृते नान्यत संसारोत्थरणं प्रति।
कुलज्ञानस्य माहात्म्यम् अत्र उक्तम् अस्मिन् तन्त्रे कि यथा न भ्राजन्ते रवौ स्थितौ तत्र सूर्येण हतप्रभाः तारागणाः न भ्राजन्ते, एवमेव कुलज्ञानं न भाजते, कुलज्ञानं न प्रकाशते। नवस्थित अस्माकं पक्षे तु एभ्यः लब्धजन्मानः कुलज्ञानं प्रकाशते। तो तस्मात् कुलादृते ज्ञानं नान्यत् संसार उद्धरणं प्रति, कुलज्ञानं मन्तरेण संसार सागरात् उद्धरणाय कश्चित् अन्यं ज्ञानं नास्ति। तत्र संसारात् संसारान्तरम् एव अन्यानि ज्ञानानि प्रापयितुं समर्थाः भवन्ति। वैष्णवशास्त्रेषु अन्यत्र पशुशास्त्रेषु यदधीतं तेन तत्तत् शास्त्रस्य प्रतिपाद्यानां लोकपर्यन्तं गतिर्भवति। किन्तु कुलज्ञानं, कुलं नाम अत्र प्रपञ्चं, कुलं नाम कुलं शक्तिरित्याहुः यत्किमपि शक्त्यान्तर्वर्तितं, कुलं वा अकुलं वा अकुलस्य शिवस्य स्वात्मा भेदेन अभ्युपगमकत्वात् कुलज्ञानम् एव तावत् स्यात्। मायामेतां तरन्ति ते, तत्र माया अर्थात् कुलज्ञानेनैव जनाः कुलोत्तीर्णं शिवं स्वात्मा भेदेन अभ्युपगन्तुं शक्यन्ते। तो कुलादृते नान्यद संसारोद्धरण अथाधुना अयम् आगमार्थ प्रतिपादक चिदगगनचंद्रिका नाम ग्रंथ व्याजेन मया मातुः पराम्बायाः स्तुतिरेव प्रवक्तृश्रोत्रीणां संसाराक्रांत संसार क्रांतार कांतारदावाग्निदह्यमानानां तापत्रयोपशमनाय कृता इति तृतीयेन पद्येन आह। इदानीं तृतीये श्लोके वर्तते अनुबन्धः ग्रन्थारम्भ हेतुः। गणेशः अस्मिन् आसमन्तात् प्रारीप्सितस्य ग्रन्थस्य निर्माणे रचनायाम् अध्ययने अध्यापने च प्रतिबन्धाः विघ्नानि न सन्तु इति कृत्वा गणेशः प्रार्थितः। गणेशश्च गणेशस्य पारमार्थिकं रूपम् अत्र अभिष्टुतं। तदनन्तरं द्वितीये भगवान् शिवः प्रार्थितः। व्यपनयतु वस्तामसी वृत्तिरीशः, ईशः भवतां तामसी वृत्तिः यया ध्यनध्यापने व्यवधानं क्रियते, अन्यथा ग्रहणं वा भवति अग्रहणं वा भवति, तादृशीं वृत्तिं व्यपनयतु। इदानीं तृतीये यत् आरम्भे अस्माभिः कश्चित् विवादः प्रस्तुतं, तस्य समाधानं तृतीये श्लोके जायते। इह कालिदास चंद्र प्रसूतिरानंदिनी स्तुतिर्व्याजात्। पठ्यतां भोवी जी स्वामी चरण। इह कालिदास चंद्र प्रसूतिरानंदनी स्तुतिर्व्याजात् चिदगगन चंद्रिकाब्धेः चिद गगन चंद्रिकाब्देः शमयतु संसार दवथुं वः। समयतु संसारदावदवथुं वः। भवतां संसारस्य संसार दावः अथुम् अत्र अथुच प्रत्ययः वर्तते। वः शमयतु चिद गगन चंद्रिकायाः अब्धेः शमयतु। ये संसार दावा भवतां प्रशमतु। अस्य इह कालिदास चंद्रः, अत्र कालिदासः एव चंद्रः। तत्र कालिदासः स्वयं स्वात्मानं चंद्रवत् आह्लादनेन सुखयति। कान् संसारदावदग्धान्, संसारदावदग्धानां संसारदाव घर्म, अत्र घर्म नाम त्रिविधताप उपतप्तानां संसारदावस्य दाह शमयतु इत्यस्य पदसंगति। इह ग्रंथे चिदगगन चंद्रिका काव्ये चिदगगन चंद्रिका रूपो ग्रंथ एव अब्धिः तस्य व्याजा। यथा समुद्रे गहनता भवति, मिश्रा महाभाग आज्ञा स्वामिपादा। अथाः समुद्रः अतीव गहनं भवति, एवं अतीव गभीराशयः प्रसन्नः दृष्टफलः प्रसादः यथा सर्वेषां काव्यानां भवति। किन्तु अस्य गहनं समुद्रवत् गंभीरत्वात् अस्य चिदगगन चंद्रिका रूप ग्रंथस्य समुद्रस्य
अवगाहनाय अवगाहनं तत्फलं किं भवति तत्र उदेति कालिदासचन्द्रः। तस्य व्याजात् कालिदास चंद्र प्रसूति कालिदास एव चंद्रा तस्मात् तस्य प्रसूति प्रसूतिः प्रसवो तस्य तेन यस्यां निर्मितम् सा। इदं काव्यं भवदादीनां संसारदावदवथुं शमयतु। अस्य व्याख्यानं श्वः अध्येष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घनस्वात्म परमार्थाभास। नारायण नमस्ते स्वामी जी। प्रणमिते स्वामी जी। प्रणम्यन्ते स्वामिपादाः। प्रणाम स्वामी नमस्ते स्वामी जी। नमो नारायण नमो नारायण स्वामीपादः। हरि ओम। स्पर्श गुरु जी।